श्री राधा गोपाल कवचम पार्वत्युवाच कैलाश शिखरे रम्ये गौरी पृच्छति शंकरम ब्रह्मांडाखिलनाथस्त्वं सृष्टि संहार कारकः त्वमेव पूज्यसे लोकैर् ब्रह्म विष्णु सुरादिभिः नित्यं पठसि देवेश कस्य स्तोत्रं महेश्वर आश्चर्यमिदमत्यन्तं जायते मम शंकर तत्प्राणेश महाप्राज्ञ संशयं छिन्धि शंकर श्री महादेव उवाच धन्यासि कृत पुण्यासि पार्वती प्राणवल्लभी रहस्याति रहस्यं च यत्पृच्छसि वरानने स्त्री स्वभावान् महादेवी पुनस्त्वं परिपृच्छसि गोपनीयं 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 प्रयत्नतः दत्ते च सिद्धिहानिः स्यात् तस्माद्यत्नेन गोपयेत् इदं रहस्यं परमं पुरुषार्थप्रदायकं धनरत्नौघमाणिक्य तुरंगमगजादिकं ददाति स्मरणादेव महामोक्षप्रदायकं तत्तेहं संप्रवक्ष्यामि शृणुष्वावहिताप्रिये योऽसौ निरञ्जनो देवश् चिस्वरूपी जनार्दनः संसारसागरोत्तार कारणाय सदा नृणां श्रीरङ्गादिकरूपेण त्रैलोक्यं व्याप्य तिष्ठति ततो लोका महामूढा विष्णुभक्तिविवर्जिताः निश्चयं नाधिगच्छन्ति पुनर्नारायणो हरिः निरञ्जनो निराकारो भक्तानां प्रीतिकामदः वृन्दावन विहाराय गोपालरूपमुद्वहन् मुरलीवादनाधारी राधायै प्रीतिमावहन् अंशांशेभ्यः समुन्मील्य पूर्णरूपकलायुतः श्रीकृष्णचन्द्रो भगवान् नन्दगोपवरोद्यतः धरणीरूपिणी माता यशोदानन्ददायिनी द्वाभ्यां प्रयाचितो नाथो देवक्यां वसुदेवतः ब्रह्मणाभ्यर्थितो देवो देवैरपि सुरेश्वरी जातो वन्यां मुकुन्दोऽपि मुरलीवेदरीचिका तया सार्धं वचः कृत्वा ततो जातो महीतले संसारसार सर्वस्वं श्यामलं महदुज्ज्वलम् एतज्ज्योतिरहं वेद्यं चिन्तयामि सनातनं गौरतेजो विनायस्तु श्यामतेजः समर्चयेत् जपेद्वाध्यायते वापि स भवेत् पातके शिवे स ब्रह्मासुरापि च स्वर्णस्ते च पञ्चमः एतैर्दोषैर्विलिप्येत तेजोभेदान्महेश्वरी यस्माज्ज्योतिरभूद्वेधा राधा माधवरूपकं तस्मादिदं महादेवी गोपालेनैवं शायितं दुर्वाससो मुनिर्मोहि कार्तिक्यां रासमण्डले ततः पृष्टवती राधा सन्देहं भेदमात्मनः निरञ्जनासमुत्पन्नं मयाधीतं जगन्मयि श्रीकृष्णेन ततः प्रोक्तं राधायै नारदाय च ततो नारदतः सर्वं विरला वैष्णवास्तथा कलौ जानन्ति देवेशे गोपनीयं प्रयत्नतः शठाय कृपणायाथ दाम्भिकाय सुरेश्वरी ब्रह्महत्यामवाप्नोति तस्माद्यत्नेन गोपयेत् पार्वत्युवाच कैलासशिखरे रम्ये गौरी पृच्छति शंकरं ब्रह्मांडाखिलनाथस्त्वं सृष्टिसंहारकारकः त्वमेव पूज्यसे लोकैर् ब्रह्म विष्णु सुरादिभिः नित्यं पठसि देवेश कस्य स्तोत्रं महेश्वर आश्चर्यमिदमत्यन्तं जायते मम शंकर तत्प्राणेश महाप्राज्ञ संशयं छिन्धि शंकर श्री महादेव उवाच धन्यासि कृत पुण्यासि पार्वती प्राणवल्लभी रहस्याति रहस्यं च यत्पृच्छसि वरानने स्त्री स्वभावान् महादेवी पुनस्त्वं परिपृच्छसि
गोपनीयं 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 प्रयत्नतः दत्ते च सिद्धिहानिः स्यात् तस्माद्यत्नेन गोपयेत् इदं रहस्यं परमं पुरुषार्थप्रदायकं धनरत्नौघमाणिक्य तुरंगमगजादिकं ददाति स्मरणादेव महामोक्षप्रदायकं तत्तेहं संप्रवक्ष्यामि शृणुष्वावहिताप्रिये योऽसौ निरञ्जनो देवश् चिस्वरूपी जनार्दनः संसारसागरोत्तार कारणाय सदा नृणां श्रीरङ्गादिकरूपेण त्रैलोक्यं व्याप्य तिष्ठति ततो लोका महामूढा विष्णुभक्तिविवर्जिताः निश्चयं नाधिगच्छन्ति पुनर्नारायणो हरिः निरञ्जनो निराकारो भक्तानां प्रीतिकामदः वृन्दावनविहाराय गोपालरूपमुद्वहन् मुरलीवादनाधारी राधायै प्रीतिमावहन् अंशांशेभ्यः समुन्मील्य पूर्णरूपकलायुतः श्रीकृष्णचन्द्रो भगवान् नन्दगोपवरोद्यतः धरणीरूपिणी माता यशोदानन्ददायिनी द्वाभ्यां प्रयाचितो नाथो देवक्यां वसुदेवतः ब्रह्मणाभ्यर्थितो देवो देवैरपि सुरेश्वरी जातो वन्यां मुकुन्दोऽपि मुरलीवेदरीचिका तया सार्धं वचः कृत्वा ततो जातो महीतले संसारसार सर्वस्वं श्यामलं महदुज्ज्वलम् एतज्ज्योतिरहं वेद्यं चिन्तयामि सनातनं गौरतेजो विनायस्तु श्यामतेजः समर्चयेत् जपेद्वाध्यायते वापि स भवेत् पातके शिवे स ब्रह्महासुरापि च स्वर्णस्ते च पञ्चमः एतैर्दोषैर्विलिप्येत तेजो भेदान्महेश्वरी यस्माज्ज्योतिरभूद्वेधा राधा माधवरूपकं तस्मादिदं महादेवी गोपालेनैवं शायितं दुर्वाससो मुनिर्मोहि कार्तिक्यं रासमण्डले ततः पृष्टवती राधा सन्देहं भेदमात्मनः निरञ्जना समुत्पन्नं मयाधीतं जगन्मयि श्रीकृष्णेन ततः प्रोक्तं राधायै नारदाय च ततो नारदतः सर्वं विरला वैष्णवास्तथा कलौ जानन्ति देवेशि गोपनीयं प्रयत्नतः शठाय कृपणायाथ दाम्भिकाय सुरेश्वरी ब्रह्महत्यामवाप्नोति तस्माद्यत्नेन गोपयेत् पार्वत्युवाच कैलासशिखरे रम्ये गौरी पृच्छति शंकरं ब्रह्माण्डाखिलनाथस्त्वं सृष्टिसंहारकारकः त्वमेव पूज्यसे लोकैर्ब्रह्मविष्णुसुरादिभिः नित्यं पठसि देवेश कस्य स्तोत्रं महेश्वर आश्चर्यमिदमत्यन्तं जायते मम शंकर तत्प्राणेश महाप्राज्ञ संशयं छिन्धि शंकर श्रीमहादेव उवाच धन्यासि कृतपुण्यासि पार्वती प्राणवल्लभे रहस्यातिरहस्यं च यत्पृच्छसि वरानने स्त्रीस्वभावान् महादेवी पुनस्त्वं परिपृच्छसि गोपनीयं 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 प्रयत्नतः दत्ते च सिद्धिहानिः स्यात् तस्माद्यत्नेन गोपयेत् इदं रहस्यं परमं पुरुषार्थप्रदायकं धनरत्नौघमाणिक्य तुरंगमगजादिकं ददाति स्मरणादेव महामोक्षप्रदायकं तत्तेहं संप्रवक्ष्यामि शृणुष्वावहिताप्रिये योऽसौ निरञ्जनो देवश् चिस्वरूपी जनार्दनः संसारसागरोत्तार कारणाय सदा नृणां श्रीरङ्गादिकरूपेण त्रैलोक्यं व्याप्य तिष्ठति ततो लोका महामूढा विष्णुभक्तिविवर्जिताः निश्चयं नाधिगच्छन्ति
पुनर्नारायणो हरिः निरञ्जनो निराकारो भक्तानां प्रीतिकामदः वृन्दावन विहाराय गोपाल रूपमुद्वहन् मुरलीवादनाधारी राधायै प्रीतिमावहन् अंशांशेभ्यः समुन्मील्य पूर्णरूपकलायुतः श्रीकृष्णचन्द्रो भगवान् नन्दगोपवरुद्यतः धरणीरूपिणी माता यशोदानन्ददायिनी द्वाभ्यां प्रयाचितो नाथो देवक्यां वसुदेवतः ब्रह्मणाभ्यर्थितो देवो देवैरपि सुरेश्वरी जातो वन्यां मुकुन्दोऽपि मुरलीवेदरीचिका तया सार्धं वचः कृत्वा ततो जातो महीतले संसारसार सर्वस्वं श्यामलं महदुज्ज्वलम् एतज्ज्योतिरहं वेद्यं चिन्तयामि सनातनम् गौरतेजो विनायस्तु श्यामतेजः समर्चयेत् जपेद्वा ध्यायते वापि स भवेत् पातके शिवे स ब्रह्मासुरापि च स्वर्णस्ते च पञ्चमः एतैर्दोषैर्विलिप्येत तेजो भेदान् महेश्वरी यस्माज्ज्योतिरभूद्वेधा राधा माधवरूपकम् तस्मादिदं महादेवी गोपालेनैवं शायितं दुर्वाससो मुनिर्मोहि कार्तिक्यं रासमण्डले ततः पृष्टवती राधा सन्देहं भेदमात्मनः निरञ्जना समुत्पन्नं मयाधीतं जगन्मयि श्रीकृष्णेन ततः प्रोक्तं राधायै नारदाय च ततो नारदतः सर्वं विरला वैष्णवास्तथा कलौ जानन्ति देवेशि गोपनीयं प्रयत्नतः शठाय कृपणायाथ दाम्भिकाय सुरेश्वरी ब्रह्महत्यामवाप्नोति तस्माद्यत्नेन गोपयेत् पार्वत्युवाच कैलासशिखरे रम्ये गौरी पृच्छति शंकरं ब्रह्माण्डाखिलनाथस्त्वं सृष्टिसंहारकारकः त्वमेव पूज्यसे लोकैर्ब्रह्मविष्णुसुरादिभिः नित्यं पठसि देवेश कस्य स्तोत्रं महेश्वर आश्चर्यमिदमत्यन्तं जायते मम शंकर तत्प्राणेश महाप्राज्ञ संशयं छिन्धि शंकर श्रीमहादेव उवाच धन्यासि कृतपुण्यासि पार्वती प्राणवल्लभे रहस्यातिरहस्यं च यत्पृच्छसि वरानने स्त्रीस्वभावान् महादेवी पुनस्त्वं परिपृच्छसि गोपनीयं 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 प्रयत्नतः दत्ते च सिद्धिहानिः स्यात् तस्माद्यत्नेन गोपयेत् इदं रहस्यं परमं पुरुषार्थप्रदायकं धनरत्नौघमाणिक्य तुरङ्गमगजादिकं ददाति स्मरणादेव महामोक्षप्रदायकं तत्तेऽहं संप्रवक्ष्यामि शृणुष्वावहिताप्रिये योऽसौ निरञ्जनो देवश्चिस्वरूपी जनार्दनः संसारसागरोत्तार कारणाय सदा नृणां श्रीरङ्गादिकरूपेण त्रैलोक्यं व्याप्य तिष्ठति ततो लोका महामूढा विष्णुभक्तिविवर्जिताः निश्चयं नाधिगच्छन्ति पुनर्नारायणो हरिः निरञ्जनो निराकारो भक्तानां प्रीतिकामदः वृन्दावन विहाराय गोपालरूपमुद्वहन् मुरलीवादनाधारी राधायै प्रीतिमावहन् अंशांशेभ्यः समुन्मील्य पूर्णरूपकलायुतः श्रीकृष्णचन्द्रो भगवान् नन्दगोपवरुद्यतः धरणीरूपिणी माता यशोदानन्ददायिनी द्वाभ्यां प्रयाचितो नाथो देवक्यां वसुदेवतः ब्रह्मणाभ्यर्थितो देवो देवैरपि सुरेश्वरी जातो वन्यां मुकुन्दोऽपि मुरलीवेदरीचिका तया सार्धं वचः कृत्वा ततो जातो महीतले
संसार सारे सर्वस्वम श्यामलम महदुज्ज्वलम एतज्ज्योतिरहम वेद्यम चिंतयामि सनातनम गौरतेजो विनायस्तु श्याम तेजः समर्चयेत् जपेद्वा ध्यायते वापि स भवेत् पातके शिवे स ब्रह्मासुरापि च स्वर्णस्ते च पञ्चमः एतैर्दोषैर्विलिप्येत तेजो भेदान्महेश्वरी यस्माज्ज्योतिरभूद्वेधा राधा माधवरूपकम् तस्मादिदं महादेवी गोपालेनैवं शायितं दुर्वाससो मुनिर्मोहि कार्तिक्यं रासमण्डले ततः पृष्टवती राधा संदेहं भेदमात्मनः निरञ्जना समुत्पन्नं मयाधीतं जगन्मयि श्रीकृष्णेन ततः प्रोक्तं राधायै नारदाय च ततो नारदतः सर्वं विरला वैष्णवास्तथा कलौ जानन्ति देवेशि गोपनीयं प्रयत्नतः शठाय कृपणायाथ दाम्भिकाय सुरेश्वरी ब्रह्महत्यामवाप्नोति तस्माद्यत्नेन गोपयेत् पार्वत्युवाच कैलासशिखरे रम्ये गौरी पृच्छति शंकरं ब्रह्माण्डाखिलनाथस्त्वं सृष्टिसंहारकारकः त्वमेव पूज्यसे लोकैर् ब्रह्म विष्णु सुरादिभिः नित्यं पठसि देवेश कस्य स्तोत्रं महेश्वर आश्चर्यमिदमत्यन्तं जायते मम शंकर तत्प्राणेश महाप्राज्ञ संशयं छिन्धि शंकर श्रीमहादेव उवाच धन्यासि कृतपुण्यासि पार्वती प्राणवल्लभे रहस्यातिरहस्यं च यत्पृच्छसि वरानने स्त्री स्वभावान् महादेवी पुनस्त्वं परिपृच्छसि गोपनीयं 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 प्रयत्नतः दत्ते च सिद्धिहानिः स्यात् तस्माद्यत्नेन गोपयेत् इदं रहस्यं परमं पुरुषार्थप्रदायकं धनरत्नौघमाणिक्य तुरंगमगजादिकं ददाति स्मरणादेव महामोक्षप्रदायकं तत्तेहं संप्रवक्ष्यामि शृणुष्वावहिताप्रिये योऽसौ निरञ्जनो देवश्चिस्वरूपी जनार्दनः संसारसागरोत्तार कारणाय सदा नृणां श्रीरङ्गादिकरूपेण त्रैलोक्यं व्याप्य तिष्ठति ततो लोका महामूढा विष्णुभक्तिविवर्जिताः निश्चयं नाधिगच्छन्ति पुनर्नारायणो हरिः निरञ्जनो निराकारो भक्तानां प्रीतिकामदः वृन्दावनविहाराय गोपालरूपमुद्वहन् मुरलीवादनाधारी राधायै प्रीतिमावहन् अंशांशेभ्यः समुन्मील्य पूर्णरूपकलायुतः श्रीकृष्णचन्द्रो भगवान् नन्दगोपवरुद्यतः धरणीरूपिणी माता यशोदानन्ददायिनी द्वाभ्यां प्रयाचितो नाथो देवक्यां वसुदेवतः ब्रह्मणाभ्यर्थितो देवो देवैरपि सुरेश्वरी जातो वन्यां मुकुन्दोऽपि मुरलीवेदरीचिका तया सार्धं वचः कृत्वा ततो जातो महीतले संसारसार सर्वस्वं श्यामलं महदुज्ज्वलम् एतज्ज्योतिरहं वेद्यं चिन्तयामि सनातनं गौरतेजो विनायस्तु श्यामतेजः समर्चयेत् जपेद्वा ध्यायते वापि स भवेत् पातके शिवे स ब्रह्मासुरापि च स्वर्णस्ते च पञ्चमः एतैर्दोषैर्विलिप्येत तेजो भेदान्महेश्वरी यस्माज्ज्योतिरभूद्वेधा राधा माधवरूपकं तस्मादिदं महादेवी गोपालेनैवं शायितं दुर्वाससो मुनिर्मोहि कार्तिक्यं रासमण्डले ततः पृष्टवती राधा संदेहं भेदमात्मनः निरञ्जना समुत्पन्नं मयाधीतं जगन्मयि
श्रीकृष्णेन ततः प्रोक्तं राधायै नारदाय च ततो नारदतः सर्वं विरला वैष्णवास्तथा कलौ जानन्ति देवेशि गोपनीयं प्रयत्नतः शठाय कृपणायाथ दाम्भिकाय सुरेश्वरी ब्रह्महत्यामवाप्नोति तस्माद्यत्नेन गोपयेत्। पार्वत्युवाच कैलासशिखरे रम्ये गौरी पृच्छति शंकरं ब्रह्माण्डाखिलनाथस्त्वं सृष्टिसंहारकारकः त्वमेव पूज्यसे लोकैर्ब्रह्मविष्णुसुरादिभिः नित्यं पठसि देवेश कस्य स्तोत्रं महेश्वर आश्चर्यमिदमत्यन्तं जायते मम शंकर तत्प्राणेश महाप्राज्ञ संशयं छिन्धि शंकर। श्रीमहादेव उवाच धन्यासि कृतपुण्यासि पार्वती प्राणवल्लभी रहस्यातिरहस्यं च यत्पृच्छसि वरानने स्त्री स्वभावान् महादेवी पुनस्त्वं परिपृच्छसि गोपनीयं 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 प्रयत्नतः दत्ते च सिद्धिहानिः स्यात् तस्माद्यत्नेन गोपयेत्। इदं रहस्यं परमं पुरुषार्थप्रदायकं धनरत्नौघमाणिक्य तुरंगमगजादिकं ददाति स्मरणादेव महामोक्षप्रदायकं तत्तेहं संप्रवक्ष्यामि शृणुष्वावहिताप्रिये योऽसौ निरञ्जनो देवश् चिस्वरूपी जनार्दनः संसारसागरोत्तार कारणाय सदा नृणां श्रीरङ्गादिकरूपेण त्रैलोक्यं व्याप्य तिष्ठति। ततो लोका महामूढा विष्णुभक्तिविवर्जिताः निश्चयं नाधिगच्छन्ति पुनर्नारायणो हरिः निरञ्जनो निराकारो भक्तानां प्रीतिकामदः वृन्दावनविहाराय गोपालरूपमुद्वहन् मुरलीवादनाधारी राधायै प्रीतिमावहन् अंशांशेभ्यः समुन्मील्य पूर्णरूपकलायुतः श्रीकृष्णचन्द्रो भगवान् नन्दगोपवरोद्यतः धरणीरूपिणी माता यशोदानन्ददायिनी द्वाभ्यां प्रयाचितो नाथो देवक्यां वसुदेवतः ब्रह्मणाभ्यर्थितो देवो देवैरपि सुरेश्वरी जातो वन्यां मुकुन्दोऽपि मुरलीवेदरीचिका तया सार्धं वचः कृत्वा ततो जातो महीतले संसारसार सर्वस्वं श्यामलं महदुज्ज्वलम् एतज्ज्योतिरहं वेद्यं चिन्तयामि सनातनं गौरतेजो विनायस्तु श्यामतेजः समर्चयेत् जपेद्वाध्यायते वापि स भवेत् पातके शिवे स ब्रह्मासुरापि च स्वर्णस्ते च पञ्चमः एतैर्दोषैर्विलिप्येत तेजो भेदान् महेश्वरी यस्माज्ज्योतिरभूद्विधा राधा माधवरूपकं तस्मादिदं महादेवी गोपालेनैवं शायितं दुर्वाससो मुनिर्मोहि कार्तिक्यं रासमण्डले ततः पृष्टवती राधा सन्देहं भेदमात्मनः निरञ्जना समुत्पन्नं मयाधीतं जगन्मयि श्रीकृष्णेन ततः प्रोक्तं राधायै नारदाय च ततो नारदतः सर्वं विरला वैष्णवास्तथा कलौ जानन्ति देवेशि गोपनीयं प्रयत्नतः शठाय कृपणायाथ दाम्भिकाय सुरेश्वरी ब्रह्महत्यामवाप्नोति तस्माद्यत्नेन गोपयेत्। पार्वत्युवाच कैलासशिखरे रम्ये गौरी पृच्छति शंकरं ब्रह्माण्डाखिलनाथस्त्वं सृष्टिसंहारकारकः त्वमेव पूज्यसे लोकैर्ब्रह्मविष्णुसुरादिभिः नित्यं पठसि देवेश कस्य स्तोत्रं महेश्वर आश्चर्यमिदमत्यन्तं जायते मम शंकर तत्प्राणेश महाप्राज्ञ
संशयं छिन्धि शंकर। श्री महादेव उवाच, धन्यासि कृत पुण्यासि पार्वती प्राणवल्लभी, रहस्याति रहस्यं च यत् पृच्छसि वरानने। स्त्री स्वभावान् महादेवी पुनस्त्वं परिपृच्छसि, गोपनीयं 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 प्रयत्नतः, दत्ते च सिद्धिहानिः स्यात् तस्माद्यत्नेन गोपयेत्। इदं रहस्यं परमं पुरुषार्थप्रदायकं, धनरत्नौघमाणिक्य तुरंगमगजादिकं, ददाति स्मरणादेव महामोक्षप्रदायकं। तत्तेहं संप्रवक्ष्यामि शृणुष्वावहिताप्रिये, योऽसौ निरञ्जनो देवश् चिस्वरूपी जनार्दनः, संसारसागरोत्तार कारणाय सदा नृणां, श्रीरङ्गादिकरूपेण त्रैलोक्यं व्याप्य तिष्ठति। ततो लोका महामूढा विष्णुभक्तिविवर्जिताः, निश्चयं नाधिगच्छन्ति पुनर्नारायणो हरिः। निरञ्जनो निराकारो भक्तानां प्रीतिकामदः, वृन्दावनविहाराय गोपालरूपमुद्वहन्, मुरलीवादनाधारी राधायै प्रीतिमावहन्। अंशांशेभ्यः समुन्मील्य पूर्णरूपकलायुतः श्रीकृष्णचन्द्रो भगवान् नन्दगोपवरोद्यतः, धरणीरूपिणी माता यशोदानन्ददायिनी, द्वाभ्यां प्रयाचितो नाथो देवक्यां वसुदेवतः, ब्रह्मणाभ्यर्थितो देवो देवैरपि सुरेश्वरी, जातो वन्यां मुकुन्दोऽपि मुरलीवेदरीचिका, तया सार्धं वचः कृत्वा ततो जातो महीतले। संसारसार सर्वस्वं श्यामलं महदुज्ज्वलम्, एतज्ज्योतिरहं वेद्यं चिन्तयामि सनातनम्। गौरतेजो विनायस्तु श्यामतेजः समर्चयेत्, जपेद्वा ध्यायते वापि स भवेत् पातके शिवे, स ब्रह्मासुरापि च स्वर्णस्ते च पञ्चमः। एतैर्दोषैर्विलिप्येत तेजो भेदान् महेश्वरी, यस्माज्ज्योतिरभूद्वेधा राधा माधवरूपकम्। तस्मादिदं महादेवी गोपालेनैवं शायितं, दुर्वाससो मुनिर्मोहि कार्तिक्यं रासमण्डले। ततः पृष्टवती राधा सन्देहं भेदमात्मनः, निरञ्जना समुत्पन्नं मयाधीतं जगन्मयि। श्रीकृष्णेन ततः प्रोक्तं राधायै नारदाय च, ततो नारदतः सर्वं विरला वैष्णवास्तथा, कलौ जानन्ति देवेशि गोपनीयं प्रयत्नतः। शठाय कृपणायाथ दाम्भिकाय सुरेश्वरी, ब्रह्महत्यामवाप्नोति तस्माद्यत्नेन गोपयेत्। श्रीराधा गोपाल कवचम् श्रीराधा गोपालयोर्पणमस्तु। ॐ श्रीराधा गोपालाय नमः। ॐ श्रीकृष्णाय नमः।